मिनीसमरुणोज्ज्वलकान्तिमन्तम् मौनीश्रवृन्दसुरवन्दितपादपद्मम् नीरेजसम्भवमुकुन्द शिवस्वरूपम् श्रीभास्करं भुवनबान्धवमाश्रयामि मार्ताण्डमीशमखिलात्मकमंसुमन्तम् आनन्दरूपमणिमादिकसिद्धिदं च आदस्तमद्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयमाश्रयामि सप्तास्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमति निर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणाधिपमाश्रयामि पापातिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तिप्रियं सकलसाक्षिणमप्रमेयं सर्वात्मकं सकलरोगहरं प्रसन्नं श्रीभास्करं जगदधीश्वरमाश्रयामि ज्योतिस्वरूपमगसञ्चयनाशकं च तापत्रयान्तकमनन्तशुभप्रदं च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमहृष्टिदमाश्रितानाम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगपतीश्वरमाश्रयामि आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मी नृसिंहकविपालकमाश्रयामि। फलश्रुति श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्